श्रीवाराही देव्यै नमः। क्षीरेण स्नापयामि। ॐ आपो इष्टमयो भुवस्तानि ऊर्जे ददातनः वकेरणाय चक्षुषे योमस्य तस्य भाजाय तेन भवसतीर्वमातरः तस्मारङ्गमामावो यस्य क्षयाय जिन्वत आपो जनयता जनः इति कलशोदकेन स्नापयामि। పెరుగు తీసుకో। ॐ दधिग्राहुर्नो अकारिशं जिष्णोरस्वस्य वाजिनः सुरभिनो मुखाकारत् प्राण आयुगुंशितायुषत् श्रीवाराही देव्यै नमः। रत्ना स्नापयामि। दधि अनन्तरं कलशोदकम्। ॐ आपो इष्टमयो भुवस्तान भूजे ददातनः मकेरणाय चक्षुषे योगशिवतमोरसः तस्य भाजाय तेन हंसतीरवमातरः तस्मारङ्गमामावः यस्य क्षयाय जिन्वत आपो जनयता जनः। కలశోదకేన స్నాపయామి। అనంతరం నెయ్యి తీసుకురా, నెయ్యి పుష్పంతో। ఓం శుక్రమసి జ్యోతిరసి తేజోసి దేవో వా సవితోత్పునః పచిత్రేణ పవిత్రేణ వసో సూర్యస్య రశ్మిభిः శ్రీవారాహీ దేవ్యై నమః। ఆజ్యేన స్నాపయామి। కలశోదకం। ఓం आपो इष्टमयो भुवस्तान भूजे ददातनः मकेरणाय चक्षुषे योगशिवतमो रसः तस्य भाजाय तेन हंसतीरवमातरः तस्मारङ्गमामावः यस्य क्षयाय जिन्वत आपो जनयता जनः इति कलशोदकेन स्नापयामि। తేనె। ॐ मधुमातारुतायते मधुक्षरन्ति सिन्धवः मातृर्नस्तोषधिः मधुनक्तमुदोषसि मधुमात्पार्थिवगं रजः मधुर्द्यौरस्तु नः पिता मधुमाम्ने वनस्पतिर्मधुमागम् अस्तु सूर्याः माद्भिर्गावो भवन्तु नः। श्रीवाराही देव्यै नमः। मधुना स्नापयामि। कलशोदकम्। ॐ आपो इष्टमयो भुवस्तान ऊर्जे ददातनः मकेरणाय चक्षुषे योगशिवतमो रसः तस्य भाजाय तेन हंसतीरवमातरः तस्मारङ्गमामावः यस्य क्षयाय जिन्वत आपो जनयता जनः। कलशोदकेन स्नापयामि। चक्कर। ॐ स्वादुः पवस्य दिव्याय जन्मने स्वादुरिन्द्रियाय सुखबीजुनाम्ने स्वादुर्मित्राय वरुणाय वायवे बृहस्पतये मधुमागम् आदाभ्यः इति शर्करेण स्नापयामि। बृहस्पति प्रसूतस्थानो मुञ्चत्वगं हसः इति नारिकेल फलोदकेन స్నాపయామి। అనంతరం మిగిలిన ఫలాలు తీసుకోవచ్చు। యప్పలివీర్యా అపలా పుష్పాయా చ పుష్పిణీః బృహస్పతి ప్రసూతస్థానో ముంచత్వగం హసః ఇది నానావిధ ఫలోదకేన స్నాపయామి। కింద పాదాలకు సమర్పించిన అది। ఇప్పుడు పాలు సమర్పిస్తూ ఉండండి। పాలు పళ్ళు అన్ని నిదానంగా। ఓం హిరణ్యవర్ణాం హరిణీం సువర్ణరజతసజాం చంద్రాం హిరణ్మయీం లక్ష్మీం జాతవేదో మమావహ తామావాహ జాతవేదో లక్ష్మీమనపగామినీం యస్యాం హిరణ్యం విందేయం కామశ్వం పురుషానహం అశ్వపూర్వాం ప్రథమజ్జాం హస్తినాద ప్రబోధినీం శ్రియం దేవీముపాహ్వయే శ్రీమాదేవీ జుషతాం కాంసోస్మితాం హిరణ్య ప్రాకారమార్గాం జ్వలంతీం తృప్తాం తర్పయే శ్రియం చంద్రాం ప్రభాసాం యశసా జ్వలంతీం శ్రియం లోకే దేవజుష్టముదారాం తాం పద్మినీం శరణం। ततोऽधिजातो वनस्पतिस्तव वृक्षोदबिल्वः तस्य फलानि तपसानुदन्तु मायान्तरायाश्च बाह्यलक्ष्मीः उपैतु मां देव सखा कीर्तिं च मणिना सह प्रादुर्भूतोऽस्मिन् राष्ट्रेऽस्मिन् कीर्तिमूर्तिं ददातु मे शुद्धिपासामलां ज्येष्ठाम् अलक्ष्मीं नाशयाम्यहम् आहुतिमसमृद्धिं च सर्वां निर्मृद मे गृहात् गन्धद्वारां दुरादर्शां नित्यपुष्टां करीषिणीम् ईश्वरीं सर्वभूतानां तामिहोपह्वये श्रियम् कुले आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह आर्द्रां यत्करिणीं यस्मिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो महावह मामावाह जातवेदो लक्ष्मीमनपगामिनीम् यस्यां हिरण्यं प्रमोदं गावो दासोऽस्मान् विन्देयं पुरुषानहम् यः सुप्रयतो भूत्वा जुगुलाभ्यासमहम् श्रियं पञ्चदशरथा श्रीकामसततं जपेत् హరి ఓం. దేవి ఉపనిషత్ చేత 81 ధార సమర్పిస్తుండగా భద్రం కర్ణేభి శృణుయామ దేవాః భద్రం పశ్యేమాక్షభిర్యజత్రాः స్థిరైరగ్నైः తుష్టువాగుంసస్తనుభిः వ్యసేమ దేవహితం యదాయుः స్వస్తి న ఇంద్రో వృద్ధశ్రవాः స్వస్తి న పూషా విశ్వవేదాः స్వస్తి నస్తార్క్ష్యో అరిష్టనేమిः స్వస్తి నో బృహస్పతిర్దదాతు. ఓం శాంతి శాంతి శాంతి. సర్వే why దేవా దేవీ ఉపతస్థుః కాశిత్వం మహాదేవి సాధయామి. హస్తపాద ప్రక్షాళయార్థం జలం సమర్పయామి. తాంబూలం. భూయీఫలే చ కర్పూరే నాగవల్లేకలలితం ఉత్తాచూర్ణ సంయుక్తం కంచుక సమస్త మంగళ ద్రవ్యాన్ని సహిత తాంబూలాన్ని సమర్పయామి. సర్వమంగళ మాంగళ్యే శివే సర్వార్థ సాధకే శరణ్యే త్రయంబకే దేవి నారాయణి నమోస్తుతే నారాయణి నమోస్తుతే నారాయణి నమోస్తుతే. ప్రథమావరణ దేవతాది ప్రీత్యర్థం ఆనందమంగళ నీరాజనం సమర్పయామి. అభీష్టసిద్ధి దేహి సర్వమే వారాయి అష్టభుజముల తల్లి వారాయి అపరంజి బొమ్మవే వారాయి పలికేను నీ నామము కరుణించుమమ్మ అమ్మ పలికేను నీ నామము కరుణించుమమ్మ. శ్రీగలివై శ్రీమాతవై కురిపించు సిరులు అష్టభుజముల తల్లి వారాయి అపరంజి బొమ్మవే వారాయి గిరివదన నీవు శత్రు సంహారిణివి దండనాదము నీవు దుష్టులకు దండించు అష్టభుజముల తల్లి వారాయి అపరంజి బొమ్మవే వారాయి హరముసరములు చేకూరిన అన్నపూర్ణవు నీవు శంఖు చక్రములు ధరించిన. వైష్ణవి నీవు అష్టభుజముల.